इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं श्रूयन्ताम् मुख्याः वार्ताः। प्रधानमन्त्रिणा प्रोक्तं घोगा हजारी इत्यनयोः मध्ये रॉ टैक्स फेरी सेवा आगामिन्याः परम्परायाः वाहनं निर्बाध कार्गो सेवायाः आधारभूत संरचना एते लक्ष्ये वर्तेते। प्रधानमन्त्रिणा पोत परिवहन मन्त्रालयस्य नाम्नः स्थाने पोत परिवहन जलमार्ग मन्त्रालयः इति नाम्नः घोषणा विहिता। जो बाइडेनः अमेरिकायाः राष्ट्रपतिः, कमला हैरिसश्च अमेरिकायाः इतिहासे प्रथमा महिला उपराष्ट्रपतिः चिता। देशे कोविड रोगात् स्वस्थीभूतामितिः 92.49% अभूत्। अपि च राष्ट्रिय राजधानी क्षेत्रे दिल्ल्याः वायुगुणवत्ता अत्यन्ता श्रेण्याम्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा प्रोक्तं घोघा हजारी इत्यनयोः मध्ये रॉ टैक्स फेरी सेवा आगामिन्याः परम्परायाः वाहनं निर्बाध कार्गो सेवायाः आधारभूत संरचना एते लक्ष्ये। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य दृश्य श्रव्य प्रणालिकया हजीरा स्थले सुरंगस्य उद्घाटनं व्यदधात्। समम् एव असौ घोगा हजारीम् अन्तरा रॉ टैक्स इति सेवा सौविध्यम् अपि समारभत। देशस्य आर्थिक विकासम् उद्दिश्य जलमार्गाणां संवर्धन दिशि महत्वपूर्णोऽयं पदक्षेपो विद्यते। अत्रावसरे श्रीमता मोदिना रॉ टैक्स सेवायाः स्थानीय उपयोगकर्तृभिः समं संवादं समाचरत्। प्रधानमन्त्री अब्रवीत् यत् सेवा इयं गुजरातवासिभ्यः सुतरां मूलभूत संरचनाम् उपलम्भयिष्यति। अमुना उक्तं यत् घोगा हजारीम् अन्तरा अनेन सञ्चाल्यमान सेवा सौविध्येन दक्षिण गुजरातस्य सौराष्ट्र वास्तव्यानां च स्वप्नं साक्षात् गतम्। दीर्घकालिकी प्रतीक्षा चापि परिपूर्णा। पोत परिवहन मन्त्रालयस्य नाम्नः स्थाने प्रधानमन्त्रिणा पोत परिवहन जलमार्ग मन्त्रालय इति नाम्नः घोषणा विहिता। प्रधानमन्त्री श्री नरेन्द्र मोदी व्यज्ञापयत् यत् प्रशासनं पोत परिवहन मन्त्रालयस्य नाम परिवर्तनं चिकीर्षति। नाम परिवर्तनस्य अनन्तरं मन्त्रालयः अयं पोत परिवहन जलमार्ग मन्त्रालयत्वेन भविता। तेन उक्तं यत् भारतं वस्तु आपूर्ति सेवायाम् आगत व्यये नैयून्यम् आपादयितुं द्रुतगत्या नैकविध सम्पर्क सौविध्यानां विकासं करोति। प्रशासनम् आन्तरिकरूपेण संयुक्तानां मार्ग रेल विमान यातायात पोत परिवहन विकासाय आधारभूत संरचनानां संवर्धनाय कार्यम् आचरति। अत्र कर्मणि गतिरोध अनुभूयमानानां गतिरोधानाम् अपाकरणाय प्रयासम् अपि करोति। श्रीमता मोदिना भणितं भारते परिवहन सेवा सौविध्यं सुदृढं कर्तुं तदीयं प्रशासनम् इतर देशापेक्षया अधिकं मूल्यव्ययं करोति। तेन प्रतिपादितं यत् वयं जलपरिवहन व्यये भूयोऽपि अपचितिम् आपादयितुं समर्थाः स्मः। ध्येयमस्ति यत् प्रधानमन्त्रिणः श्रीमोदिनः नेतृत्वयुतं प्रशासनं पारिस्थितिकतन्त्रस्य विकसनं ध्यानम् अवधारयति। ध्येयमस्ति यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वयुतं प्रशासनं पारिस्थितिकतन्त्रस्य विकसनं ध्यानम् अवधारयति। जो बाइडेनः अमेरिकायाः अग्रिमः राष्ट्रपतिः, कमला हैरिसश्च अमेरिकायाः इतिहासे प्रथमा महिला उपराष्ट्रपतिः चिता। डेमोक्रेटिक दलस्य अभ्यर्थी जो बाइडेनः अमेरिकायाः 46तमः राष्ट्रपतिः भविष्यति।
बाइडेनेन 370+ आसनानि अर्जितानि। राष्ट्रपति पदस्य स्पर्धायां रिपब्लिकन पार्टी इति दलस्य अभ्यर्थी डोनाल्ड ट्रम्प पृष्ठे अस्ति। राष्ट्रपति निर्वाचितस्य अनन्तरं श्री बाइडेन प्रोक्तवान् देशस्य नेतृत्वाय अमेरिकीय जनता समर्थनेन विश्वासेन च सम्मानितः अनुभवामि। पेन्सिल्वेनिया राज्ये प्राप्तस्य अजेयमतस्य आधारेणैव नवनिर्वाचितः राष्ट्रपतिः बाइडेनः घोषितुं निर्णीतः। जो बाइडेनस्य जयेन सहैव डेमोक्रेटिक पार्टी इति दलस्य अभ्यर्थिन्याः कमला हैरिसस्य उपराष्ट्रपतिः अपि निश्चितं वर्तते। इयं अमेरिकायाः प्रथमा महिला उपराष्ट्रपतिः भविष्यति। देशे कोविड रोगात् स्वस्थीभूतामितिः 92.49% अभूत्। स्वास्थ्य मंत्रालय विभागेन उक्तं यत् गत 24 होरायां 49,000 रोगिणः स्वस्थीभूताः। इत्थं स्वस्थीभूतानां संख्या 8,70,68,60,000 अधिका अभवत्। वर्तमाने सक्रिय प्रकरणानां संख्या सम्पूर्ण प्रकरणानां 6.03% अस्ति। अस्मिन् एव समये कोविड रोगिणां संख्या 12,000,5 परिमिता अस्ति अवशिष्टा। गते एकस्मिन् अहनि अधिक 645 रोगिणः समायाताः। सम्प्रति भारते मृत्युमितिः 1.48% अस्ति, यत् विश्वे न्यूनतमम् अस्ति। गत 24 होरायां 59,500 कोविड रोगिणः मृताः। भारतीय चिकित्सा अनुसंधान परिषदः अनुसारेण एकस्मिन् दिवसे 6,12,00,000 अधिकानि कोविड प्रतिरूपाणि परीक्षितानि। राष्ट्रिय राजधानी क्षेत्रे दिल्ल्यां वायुगुणवत्ता अत्यंत निकृष्ट श्रेण्याम्। राष्ट्रिय राजधान्यां प्रदूषणस्य कारणात् वायुगुणवत्ता निकृष्टतरा जायते। दिल्ल्याः बहुषु क्षेत्रेषु अद्य प्रातः पर्याप्ता धूमिका आच्छादिता आसीत्, यस्य कारणात् दृश्यता अपचता। निकटवर्तिषु राज्येषु शस्यावकर ज्वालनस्य वर्धमानानि प्रकरणानि नगरे प्रदूषितानां वायोः मुख्यानि कारणानि सन्ति। अद्य मध्याह्ने दिल्ल्याः वायोः गुणवत्ता अत्यन्त निकृष्ट श्रेण्याम् अस्ति। केन्द्रीय प्रदूषण नियन्त्रण विभागस्य अनुसारेण अद्य मध्याह्ने 12 वादने दिल्ल्याः वायुगुणवत्ता सूचकाङ्कः 96.3 अंकितम्। महाराष्ट्र प्रशासनेन दीपावली पर्वानन्तरं उच्चतर माध्यमिक विद्यालयाः उद्घाटयिष्यन्ति इति निर्णीतम्। अन्ते पुनरेकवारं मुख्याः वार्ताः। प्रधानमन्त्रिणा प्रोक्तं घोगा हजारी इत्यनयोः मध्ये रॉ पैक्स फेरी सेवा आगामिन्याः परम्परायाः वाहनं निर्बाध कार्गो सेवायाः आधारभूत संरचना एते लक्ष्ये वर्तेते। प्रधानमन्त्रिणा पोत परिवहन मन्त्रालयस्य नाम्नः स्थाने पोत परिवहन जलमार्ग मन्त्रालयः इति नाम्नः घोषणा विहिता। जो बाइडेनः अमेरिकायाः राष्ट्रपतिः, कमला हैरिसश्च अमेरिकायाः इतिहासे प्रथमा महिला उपराष्ट्रपतिः चिता। देशे कोविड रोगात् स्वस्थीभूतामितिः 92.49% अभूत्। अपि च राष्ट्रिय राजधानी क्षेत्रे दिल्ल्याः वायुगुणवत्ता अत्यन्ता श्रेण्याम् इति वार्ताः।